इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधीतिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी स्पेन देशस्य च प्रधानमन्त्री पेड्रो साञ्चेज इत्येषः गुजरातस्य वडोदरायां C-95-200 इत्याख्यस्य विमानस्य विनिर्माण सौविध्यस्य उद्घाटनं कृतवन्तौ, अपि च प्रतिनिधिमण्डलस्तरीयाः वार्ताः विहितवन्तौ। प्रधानमन्त्री श्रीमोदी गुजरातस्य अमरेली स्थाने भूयोऽपि 5,000 कोटि रूप्यकाणां परियोजनानाम् आधारशिलामपि स्थापितवान्। झारखण्ड राज्ये अद्य विधानसभा निर्वाचनाय नामाङ्कनपत्राणां निरीक्षणकार्यं सम्पादितम्। अद्यारभ्य देशे सतर्कता जागरूकता सप्ताहः आचर्यते। अपि च इस्राएल देशीयः प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यसौ गजापट्टिकायाम् अल्पकालिक युद्ध विरामाय मिस्रदेशस्य राष्ट्रपतेः अब्देल फत्तेह अल सीसी इत्येतस्य प्रस्तावं निरस्तीकृतवान्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी स्पेन देशस्य च प्रधानमन्त्री पेड्रो साञ्चेज इत्येषः च अद्य गुजरात राज्ये वडोदरायां C-95-200 इत्याख्यस्य विमानस्य विनिर्माणाय टाटा एयरक्राफ्ट कॉम्प्लेक्स इत्येतस्य संयुक्तरूपेण उद्घाटनं कृतवन्तौ। इयं भारते सैन्यविमानस्य विनिर्माणाय सर्वकारीयेतर क्षेत्रस्य प्रथमा अन्तिमा संयुक्तपट्टिका अस्ति। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् टाटा विमानन परिसरः वैश्विक वैमानिकीय विनिर्माणे एकत्वेन विश्वसनीय सहभागीरूपेण भारतस्य स्थितिं सुदृढं करोति इति। C-295 ट्रांसपोर्ट एयरक्राफ्ट के प्रोडक्शन की फैक्ट्री का शुभारंभ कर रहे हैं। ये फैक्ट्री भारत स्पेन संबंधों को मजबूती देने के साथ ही मेक इन इंडिया मेक फॉर द वर्ल्ड इस मिशन को भी सशक्त करने वाली है। मैं एयरबस और टाटा की पूरी टीम को बहुत बहुत शुभकामनाएं देता हूं। प्रधानमन्त्री अत्रावसरे रक्षाक्षेत्रस्य अद्वितीय विकास गतिमपि उल्लिखितवान्। असौ अवोचत् यत् देशे जीवन्तं रक्षोद्योग विनिर्माणं प्रति तस्य प्रशासनेन अनेके पदक्षेपाः उत्थाप्यन्ते। हमने डिफेंस मैन्युफैक्चरिंग में प्राइवेट सेक्टर की भागीदारी को विस्तार दिया, पब्लिक सेक्टर को एफिशिएंट बनाया। आईडेक्स यानी इनोवेशन फॉर डिफेंस एक्सीलेंस जैसी स्कीमों ने स्टार्टअप्स को गति दी। बीते 5-6 सालों में ही भारत में करीब 1,000 नए डिफेंस स्टार्टअप बने हैं। खाद्य पदार्थ चलच्चित्र पादकन्दुक इत्येतेषां माध्यमेन भारत स्पेन देशयोः जनानां प्रबल सम्बन्धान् आधृत्य प्रधानमन्त्री प्रोक्तवान् यत् उभौ देशौ 26,200 संस्कृति पर्यटन कृत्रिम मेधानां वर्षत्वेन आमानयितुं निर्णयं निर्णीतवन्तौ। अत्रावधौ स्पेनदेशीयः प्रधानमन्त्री पेड्रो साञ्चेज इत्यसौ अवोचत् यत् एयरबस टाटा इत्यनयोः मध्ये उदीयमानं सहभागित्वं भारतीय वैमानिकीय उद्योगस्य प्रगतये योगदानं प्रदास्यति, अपि च यूरोप सम्बद्धेभ्यः समवायेभ्यः नवीनान् अवसरान् अपि दास्यति। उभौ नेतारौ प्रतिनिधिमण्डलस्तरीयाः वार्ताः अपि समाचरितवन्तौ। अवधेयं वर्तते यत् प्रधानमन्त्री श्रीमोदी अद्य गुजरातस्य अमरेली स्थाने 900,400 कोटि रूप्यकाणां परिव्ययस्य परियोजनानाम् आधारशिलामपि संस्थापितवान्। उभौ नेतारौ अत्रावसरे विमानपत्तनस्थानकात् टाटा विमानपरिसरं यावत् पथप्रदर्शनम् अपि कृतवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी श्वः दृश्य श्रव्य परान्तर्जालीय माध्यमेन नवनियुक्तेभ्यः युवभ्यः 1,50,000 नियुक्तिपत्राणि वितरिष्यति। वृत्तिपरम् इदं मेलकं देशस्य 40 स्थानेषु आयोजयिष्यति। नियुक्तिपत्रप्राप्ताः युवानः विविधेषु मन्त्रालयेषु विभागेषु च कार्यरताः भविष्यन्ति। वृत्त्यवसर पदात्री मेलकमिदं प्रधानमन्त्रिणः कृतप्रतिबद्धतामपि दर्शयति। नवनियुक्ताः एते युवानः आई गॉट कर्मयोगी अन्तर्जाल पटले
एतस्मिन् उपलब्धस्य आन्तर्जालिक प्रारूपस्य कर्मयोगी प्रारम्भ इत्याख्यस्य साहाय्येन आधारभूत प्रशिक्षणस्य अवसरान् प्राप्स्यन्ति। श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उपभोक्तृ विषयक खाद्य सार्वजनिक वितरण मंत्री प्रहलाद जोशी कृषकान् आश्वासितवान् यत् प्रशासनं तण्डुल संग्रह स्वामिभिः सस्यानां क्रयणाय प्रतिबद्धमस्ति। असौ अद्य नवदिल्ल्यां भारतीय खाद्य निगम परिवेदना निवारण प्रणाल्याः उद्घाटनावधौ उक्तवान् यत् प्रशासनेन परिवेदना निवारण तन्त्राय सर्वोच्च प्राथमिकता प्रदीयते। सम्पूर्ण निवारणमपि अन्तर्जाल माध्यमेन भविष्यति। उपभोक्तारः समस्यानां निवारणं तत्र स्वचालितरूपेण समाधानानि प्राप्तुं शक्नुवन्ति इति। आज हम मिलर्स को भी कह रहे हैं, आपका जो भी ग्रीवेंसेस आएगा, दैट ग्रीवेंसेस विल बी एड्रेस्ड एंड इट विल बी एड्रेस्ड इन द मोस्ट ट्रांसपेरेंट मैनर। दो दिस सिस्टम वी हैव डन इट and with just few taps on their mobile device, our rice millers can register grievances, track its status and receive the swift resolution. झारखण्ड राज्ये अद्य प्रथमचरणीय विधानसभा निर्वाचनाय नामांकन पत्राणाम् अनुसन्धेय कार्यं जातम्। अस्मै चरणाय 5,800 प्रत्याशिभिः नामांकन पत्राणि सम्पूरितानि। एतस्मिन् प्रथमे चरणे नवम्बर मासस्य 13 दिनाङ्के मतदानं निर्धारितमस्ति। बुधवासरे च नामांकन प्रत्यावर्तनस्य अन्तिमं दिनं वर्तते। एतस्मिन् राज्ये विधानसभा निर्वाचने चरणद्वये भविष्यति। अद्य केरलस्य वायनाड संसदीय निर्वाचनाय अपि नामांकन पत्राणां निरीक्षणकार्यं सम्पादितम्। अत्रावधौ महाराष्ट्रे एकस्य चरणस्य मतदानस्य कृते, झारखण्डे च द्वितीयचरणस्य कृते नामांकन पत्राणां प्रपूरण प्रक्रिया श्वः अवसीयते। महाराष्ट्रस्य 88,200 विधानसभासनेभ्यः, झारखण्डस्य च 38 आसनेभ्यः नवम्बर मासस्य 20 दिनाङ्के मतदानं भविष्यति। तत्रैव मतगणना 23 दिनाङ्के भविष्यति। भाजपेति दलेन अद्य महाराष्ट्र विधानसभा निर्वाचनम् आलक्ष्य 25 प्रत्याशीनां स्वकीया तृतीया सूची प्रकाशिता। साम्प्रतम् अनेन दलेन अस्मै विधानसभा निर्वाचनाय 46,100 प्रत्याशीनां नामानि उद्घोषितानि। भारतीय ऋतुविज्ञान विभागेन तटीयान्ध्रप्रदेशे अद्य अतिवृष्टिः पूर्वानुमानिता। विभागेन सूचितं यत् एतादृशी स्थितिः तटीय कर्णाटक प्रदेशे अपि गुरुवासरे भविष्यति। तत्रैव तमिलनाडु, पुडुचेरी, कराईकल, केरल, माहे, लक्षद्वीप, तटीय आन्ध्रप्रदेश क्षेत्रेषु मध्यमस्तरीया वृष्टिः सम्भाव्यते। तस्मात् कारणात् देशस्य अनेकेषु भागेषु ऋतुपरिवर्तनम् अपेक्षितं वर्तते। अद्यारभ्य देशस्य विभिन्नेषु स्थानेषु सार्वजनिक जनजीवने निष्ठां प्रवर्धयितुं, भ्रष्टाचारमुक्त समाजं प्राप्तुं च सतर्कता जागरूकता सप्ताहः आचर्यते। सप्ताहस्य विषयो वर्तते राष्ट्रस्य समृद्ध्यर्थं सत्यनिष्ठायाः संस्कृतिः इति। प्रतिवर्षं भारतरत्न सरदार वल्लभभाई पटेलवर्यस्य जन्मदिवसत्वेन सतर्कता जागरूकता सप्ताहः आचर्यते। केन्द्रीय सतर्कता आयोगस्य आयुक्तः प्रवीणकुमार श्रीवास्तवः, सतर्कता आयुक्तः एएस राजीवः च नवदिल्ल्यां सीवीसी इत्यस्मिन् मुख्यालये अधिकारिभ्यः शपथवचनं दत्तवन्तौ। इस्राएल देशीयः प्रधानमन्त्री बेंजामिन नेतन्याहुः इत्यसौ गजापट्टिकायाम् अल्पकालिक युद्धविरामाय मिस्रदेशस्य राष्ट्रपतेः अब्देल फत्ताह अल सीसी इत्येतस्य प्रस्तावं निरस्तीकृतवान् इति वार्ताः।